नमो नमः नमः संस्कृताय शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात् मातरं सरस्वतीं नत्वा वयं पुनः प्रारम्भं कुर्मः अध्ययनम् अद्य अस्माकं पंचषष्टितमः अभ्यासः प्रचलिष्यति। आज हम सबका जो है 65वां अभ्यास है इस द्वितीय दीक्षा पुस्तक का। तो इसमें हम लोग चतुर्थी विभक्ति का प्रयोग कर रहे हैं। वयम चतुर्थी विभक्तेः अभ्यासं कुर्मः प्रयोगम कुर्मः। तो चतुर्थी विभक्ति के लिए के अर्थ में हिंदी में यदि कहें, हिंदी भाषायां यदि वदामः के लिए, है ना, तो राहु भानवे क्रुध्यति, ठीक है। भानु से गुस्सा कर रहे हैं कौन? राहु, भानु के ऊपर। तो भानवे, भानु शब्द उकारांत शब्द है, किंतु चतुर्थी एक वचन में भानवे। द्वितीयं वाक्यं वदतु भिषक रोगिणे, बोलिए भिषक रोगिणे क्रुध्यति। जो डॉक्टर है, वैद्य है, वह रोगी के ऊपर गुस्सा करता है। रोगी जो है वह भी डॉक्टर के ऊपर गुस्सा करता है। तो संस्कृत में बोलिए रोगी भिषजे। क्या हो जाएगा उत्तर? रोगी भिषजे, रोगी भिषजे क्रुध्यति क्रुध्यति। हाँ, चतुर्थम वाक्यम मंत्री, हाँ उत्तरम वदतु अधिकारिणे क्रुध्यति। जिस पे गुस्सा करेंगे उसमें चतुर्थी विभक्ति लगाएंगे, ठीक है। क्रुद्ध धातु के योग में का विभक्ति भवति? क्रुद्ध योगे चतुर्थी। तो भ्रात्रा, भ्राता है, भ्राता कस्मे क्रुध्यति? भ्रात्रे, भाई भाई के ऊपर गुस्सा करता है। भ्राता भ्रात्रे क्रुध्यति, भ्राता भ्रात्रे क्रुध्यति। हाँ, छठा वाक्य बोलिए बंधु बंधु बंधवे क्रुध्यति। क्रुध्यति, बंधु बंधु के ऊपर गुस्सा करता है। अब अभ्यास 66। कह कस्मे असूयति, कौन किससे ईर्ष्या करता है? असूयति, जलता है एक दूसरे से। तो अधिवक्ता अधिवक्त्रे, है ना, अधिवक्ता जो है अधिवक्ता से असूया करता है। तो अधिवक्ता अधिवक्त्रे असूयति। द्वितीयं वाक्यं वदतु विरोधी विरोधी प्रधानमंत्री ने असूयति। हाँ, तृतीयं वाक्यं भीषक भिषजे असूयति। अभियंता अभियंत्रे असूयति। ता भवते असूयति। निर्धनः धनवते असूयति। निर्धन धनवान के ऊपर हाँ असूया करता है, ठीक। मूर्ख विदुषे हो जाएगा, एक जरा सा क्या होगा? विदुषे हाँ असूयति, असूयति। मूर्ख जो है विद्वान के ऊपर असूया करता है। 67वां अभ्यास सप्तषष्टि तमः अभ्यास। राहु भानवे दुष्टः गुणवते। जैसे राहु भानु से ईर्ष्या करता है, तो राहु भानवे ईर्ष्यति। दृश्यति ईर्ष्यति, ईर्ष्यति ईर्ष्या करना। चलिए आगे बोलिए दुष्टः दुष्टः गुणवाने गुणवते ईर्ष्यति। हाँ, दरिद्रः दरिद्र धनवते ईर्ष्यति। सः अधिवक्त्रे ईर्ष्यति। सुरेशः भ्रात्रे ईर्ष्यति। शुक्राचार्य देवगुरवे ईर्ष्यति। देवगुरवे ईर्ष्यति, शोभनम, उत्तम। 68तम अभ्यास। कौरवाः अभिमन्युः, चतुर्थी एक वचन, कौरवाः अभिमन्यवे द्रुह्यन्ति, द्रोहं कुर्वन्ति।
कौरवः अभिमन्यु वो तोर आप ये करी तोर हैंग करी आगे पढ़िए। फिर निकल उसके बाद विपक्षः मुख्यमंत्री ने द्रुहति द्रुह्यति मतलब द्रोहम द्रुह्यति करोति। हाँ, अग्रे शत्रुः राज्ञे द्रुह्यति प्रतिवेशी प्रतिवेशी भ्रात्रे द्रुह्यति हाँ, पड़ोसी जो है भृत भाई से द्रोह करता है, पड़ोसी। भृत्यः भूस्वामिने द्रुह्यति चोरः धनवन्ते द्रुह्यति धनवते द्रुह्यति। अर्थावगम्यते सब सर्वे अर्थ स्पष्ट, सारे अर्थ स्पष्ट है ना। जी। चलिए अब नवषष्टितम अभ्यास 69वां अभ्यास। कह कस्मै ही स्पृह्यति। ठीक है, बोलिए। प्राणी बाला बालाः प्राणिभ्यः स्पृह्यन्ति। अस्पृह्यन्ति हाँ, कृष्णः कृष्णा धेनुभ्यः स्पृह्यति स्पृह्यति। हाँ, उसके बाद राजा विद्रभ्यः स्पृह्यति स्पृह्यति भोजः कविभ्यः स्पृह्यति स्पृहयति सज्जना साधुभ्यः स्पृहयति यन्ति बहुवचन स्पृहयन्ति स्पृहयन्ति। अग्रे सर्वे संपदे संपद्भ्यः संप्रदभ्यः संपद्भ्यः जो संपन्न व्यक्ति है। संप्रद्यः स्पृहन्ति। 17वां अभ्यास है। उदाहरणानुसारं चतुर्थ्याः एकवचने बहुवचने च वाक्यानि रचयत। अब चतुर्थी एकवचनम बहुवचनम प्रयोगम कुर्मः। यथा विदुषे, विद्वान का एकवचन चतुर्थी विदुषे, बहुवचने विद्वद्भ्यः। राज्ञे नमः हाँ, विदुषे राजभ्यः नमः धीमते नमः हाँ धीमद्भ्यः नमः। हाँ, राजभ्यः धीमद्भ्यः। अग्रे सरिते सरिते नमः सरिद्भ्यः नमः गुरुवे नमः हाँ, गुरुभ्यः नमः पित्रे नमः पितृभ्यः पितृभ्यो नमः पितृभ्यः नमः। सम्यक्। 170तमः अभ्यासः। चतुर्थ्याः द्विवचने बहुवचने च वाक्यानि रचयत। इदानीं द्विवचनं बहुवचनं प्रयोगम्। पशुभ्यां स्वस्ति पशुभ्यः स्वस्ति जन्तुभ्यां स्वस्ति जन्तुभ्यः स्वस्ति शिशुभ्यां स्वस्ति शिशुभ्यः स्वस्ति प्राणिभ्यां स्वस्ति प्राणिभ्यः स्वस्ति बहुत सुंदर। श्रीमद्भ्यां धीमद्भ्यां स्वस्ति धीमद्भ्यां स्वस्ति धीमद्भ्यः स्वस्ति साधुभ्यां स्वस्ति साधुभ्यः स्वस्ति। इसका अर्थ बताइए क्या हुआ। दो साधुओं का कल्याण हो। हाँ, दो साधु का। और बहुवचन में और बहुत सारे बहुवचन में सभी साधुओं का कल्याण हो। 270तम अभ्यास 72वां। हाँ, कवि वदामि महोदय। वदतु। कवि पशुभ्य काव्यम न लिखति। बहुवचने है महोदय। ये है तस्य श्रेयः एक वचने
प्रार्थनां करोतु। श्रेयसे। श्रेयते न महोदय, श्रेय लिखा है एक वचन है। हाँ, श्रेयसे, श्रेयसे उनकी श्रेयस, तस्य उनका श्रेयस के लिए श्रेयसे प्रार्थना। प्रार्थनां करोतु। सा तृप्तये सा तृप्तये कार्यं करोति। कार्यं करोति। तृप्तये तृप्ति के लिए। कर्मनिष्ठाः कीर्तये कीर्तये कार्यं न कार्यं न कुर्वन्ति। आशीषे ज्येष्ठानां ज्येष्ठाः आशीषे सर्वे स्पृहन्ति। स्पृहयन्ति। शत्रुभ्यः नहीं, शिशुभ्यः क्षीरं रक्षतु। हाँ, एक शिशु है तो शिशवे, और शिशवा होगा तो शिशु भ्य। ठीक है। पार्वती जी भवती कथां पठतु। चतुर्थी विभक्ति आधारिता अस्ति इयं कथा दीपावली संदर्भे। अत्र चतुर्थी विभक्तेः प्रयोगः अस्ति अधिकांशः। कः पठति? अहं पठामि। वदतु। दीपावली अपि अस्माकं राष्ट्रियोत्सवः वर्तते। आम्। अस्मिन् उत्सवे सर्वे जनाः परस्परभेदभावं विस्मृत्य आनन्दमग्नाः भवन्ति। बालाः वृद्धाः च अस्मै उत्सवाय प्रतीक्षारताः भवन्ति। अयं च महोत्सवः भारतवासिनां सर्वेषामपि महत्यै प्रसन्नतायै भवति। त्रेतायुगे कैकेय्याः वरयाचनात् अयोध्यायाः राज्ञा दशरथेन स्वपुत्राय रामाय चतुर्दशानां वर्षाणां वनवासः प्रदत्तः आसीत्। तस्य अन्तिमे वर्षे लङ्कायां निवसद्भ्यः दुष्टप्रकृतिभ्यः रक्षुभ्यः समुचितं दण्डं प्रदाय श्रीरामः अस्मिन् एव दिने सीता लक्ष्मणाभ्यां सह अयोध्यां प्रत्यावर्तितवान्। एतस्मिन् शुभे अवसरे द्वाभ्यां भ्रातृभ्यां सह सीतायै स्वागतं व्याहर्तुं अयोध्यावासिनः नगरे सर्वत्र दीपान् प्रज्वलितवन्तः। ततः आरभ्य अद्यावधि प्रतिवर्षं कार्तिकमासे अमावास्यायां तिथौ भारते दीपावली महोत्सवः महता उत्साहेन आयोजितः भवति। दीपावल्यां जनाः गृहाणि परिष्कुर्वन्ति। अस्मिन् अवसरे ते स्वमित्रेभ्यः ज्ञातिभ्यः बन्धुभ्यः सुहृद्भ्यश्च उपहारान् यच्छन्ति। परस्परम् अभिनन्दन्ति च। शिशुभ्यः मधुरं रोचते, अतः तेभ्यः जनाः मधुरं यच्छन्ति। लक्ष्म्यै नमः, गणपतये नमः इति वदन्तः सर्वे लक्ष्मी गणेशयोः पूजनं कुर्वन्ति। ग्रामीणाः पूर्वदिने एव मृद्दीपेभ्यः कुम्भकारस्य समीपं गच्छन्ति। वर्णमयीभ्यः सिक्थवर्तिकाभ्यः विपणिं गच्छन्ति। नगरे वर्णयुक्तेभ्यः विद्युद्दीपेभ्यः विद्युद्दापने सम्मर्दः भवति। शास्त्रे उक्तं
शास्त्रे उक्तम् अस्ति यत् देवाः पुष्पेभ्यः नैवेद्येभ्यः अर्घ्येभ्यः च स्पृह्यन्ति। अतः पूजकाः देवेभ्यः च पुष्पाणि नैवेद्यानि अर्घ्यानि च समर्पयन्ति। तैश्च सन्तुष्टाः देवाः भक्तजनेभ्यः आशीषः यच्छन्ति। पूजानन्तरं यजमानाः पूजकेभ्यः दक्षिणाः प्रददति। अस्मिन् दिने न कश्चित् कस्मैचित् क्रुध्यति न वा कस्मैचित् द्रुह्यति। मोबाइल में पढ़ रही हूँ ना। द्रुह्यति। पितरः स्वसन्ततिभ्यः स्फोटनकानि ददति। यतो हि किशोराः विलक्षणेभ्यः स्फोटनकेभ्यः पटाखा विलक्षणेभ्यः स्फोटनकेभ्यः विशेषेण स्पृह्यन्ति। प्रसन्नाः बालकाः बालिकाश्च स्वमित्रेभ्यः सखिभ्यः च उपहारान् यच्छन्ति। अस्मिन् महोत्सवे सर्वेभ्यः सुखाय समृद्धये च शुभेच्छाः प्रकटयन्ति। अस्यां कथायां चतुर्थी विभक्तेः अभिप्रयोगः वर्तते। बहुत्र बहुषु स्थानेषु यथा अस्मै उत्सवाय विशेषणम् अपि दृश्यते। यथा स्वपुत्राय रामाय निवसद्भ्यः दुष्टप्रकृतिभ्यः रक्षोभ्यः सीतायै सर्वत्र चतुर्थी विभक्ति ही प्रदर्शिता। स्वमित्रेभ्यः ज्ञातिभ्यः बंधुभ्यः सुहृद्भ्यः शिशुभ्यः तेभ्यः लक्ष्मी गणपतये अर्थात स्थूलाक्षरैः ही चतुर्थी विभक्ति दृश्यते। ये शब्दाः स्थूलाक्षरैः लिखिताः सन्ति ते सर्वे चतुर्थी विभक्त्यन्त शब्दाः सन्ति। तो अत्र कश्चित् प्रश्नः अस्ति, कोऽपि यदि न जानाति चेत् पृच्छतु। कहीं कोई दिक्कत समझने में किसी को पूछिए कि इसका अर्थ बताते चलो। अंजलि जी सम्यक स्पष्ट भवति अभवत् महोदय। स्पष्ट अभवत् सम्यक अभवत् महोदय। जी गुरुजी। तर्हि राज्ञा दशरथेन कस्मै वनवासः कल्पितः उत्तरं वदतु। कः वदतु। राजा दशरथेन स्वपुत्राय रामाय वनवासः कल्पितः आसीत्। बहु सम्यक्। द्वितीयः प्रश्नः, श्रीरामः केभ्यः दण्डं प्रदत्तवान्? श्रीरामः दुष्टप्रकृतिभ्यः रक्षोभ्यः दण्डं प्रदत्तवान्। शोभनम्। अयोध्यावासिनः केभ्यः स्वागतं कृतवन्तः? अयोध्यावासिनः सीतायै भ्रातृभ्यां राम लक्ष्मणाभ्यां च स्वागतं व्याहृतवन्तः। बहु शोभनम्। दीपावल्याः अवसरे जनाः केभ्यः उपहारं यच्छन्ति? दीपावल्याः अवसरे जनाः स्वमित्रेभ्यः ज्ञातिभ्यः बन्धुभ्यश्च उपहारं यच्छन्ति। ज्ञातिभ्यः बन्धुभ्यश्च। बहु सम्यक्। केभ्यः मधुरं रोचते? शिशुभ्यः मधुरं रोचते। शिशुभ्यः। शोभनम्।
जनाः किम् उच्चार्य पूजनं कुर्वन्ति? जनाः लक्ष्मी नमः गणपतये नमः इति उच्चार्याय पूजनं कुर्वन्ति। इति उच्चार्य पूजनं नहीं, उच्चार्य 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 लक्ष्मी नमः गणपतये नमः नमः। इति उच्चार्य पूजनं कुर्वन्ति जनाः। शोभनं जनाः केभ्यः तर्पणम् अर्पयन्ति? जनः देवेभ्यः ऋषिभ्यः पितृभ्यः मनुष्येभ्यः च तर्पणम् अर्पयन्ति। बहु शोभनम्। देवाः केभ्यः स्पृहन्ति? देवाः पुष्पेभ्यः नैवेद्येभ्यः अर्धेभ्यः च स्पृहयन्ति। किञ्चित् तिष्ठतु। नैवेद्येभ्यः पुनः किमस्ति? देवाः पुष्पेभ्यः नैवेद्येभ्यः अर्धेभ्यः च स्पृहन्ति। स्पृहयन्ति। स्पृह्यन्ति। शोभनम्। अग्रिमः प्रश्नः अस्ति यजमानः केभ्यः केभ्यः दक्षिणाः प्रददति? यजमानः पूजकेभ्यः दक्षिणां प्रददति। पूजकेभ्यः। शोभनम्। प्रददति। ग्रामीणाः किमर्थं कुम्भकारस्य समीपं गच्छन्ति? ग्रामीणाः मृद्दीपेभ्यः कुम्भकारस्य समीपं गच्छन्ति। बहु शोभनम्। मृद्दीपेभ्यः। अच्छा, अर्थात मिट्टी का दीप के लिए ना, मिट्टी दीपों के लिए। अग्रे एकादश प्रश्न है। हाँ, एकादश। ते किमर्थं विपणीं गच्छन्ति? ते वर्णमयीभ्यः सिक्थवर्तिकाभ्यः विपणीं गच्छन्ति। वर्णमयीभ्यः सिक्थवर्तिकाभ्यः। सिक्थवर्तिका अर्थात मोमबत्ती। मोमबत्ती। बहु सम्यक्। विद्युत् आपणे किमर्थं सम्मर्दः भवति? वर्णयुक्तेभ्यः विद्युत् दीपेभ्यः विद्युदापणे सम्मर्दः भवति। बहु सम्यक्। किशोराः केभ्यः स्पृह्यन्ति? किशोरः विलक्षणेभ्यः शब्दकारेभ्यः स्फोटनकेभ्यः विशेषेण स्पृहयन्ति। विलक्षणेभ्यः शब्दकारेभ्यः स्फोटनकेभ्यः विशेषेण अग्रे स्पृहयन्ति। पितरः केभ्यः स्फोटनकानि ददति? पितरः स्वसन्ततिभ्यः स्फोटनकानि ददति। सम्यक्। सर्वेभ्यः किमर्थं शुभेच्छाः ज्ञापयन्ति? सर्वेभ्यः सुखाय समृद्धये च शुभेच्छा ज्ञापयन्ति। बहु सम्यक्। पुनः अग्रे वयम् एतान् सर्वान् श्वः मेलयामः। बहूनि रिक्तस्थानानि सन्ति, अतः श्वः पुनः वयं पश्यामः। हाँ, आप रखिए। शान्तिमन्त्रेण समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग्। ॐ शान्ति शान्ति शान्ति। नमो नमः। नमः संस्कृताय। नमो नमः।